श्रीमदाजने भुजंग प्रयात स्त्रोत्र प्रसन्नाग प्रभा कांचनांगं जगद्भी तुषाराद्रिजैर्य तृणीभूत रोदिभूति भजे वायुपुत्रम पवित्रात्र भजे पावन भावनासं भजे भालाचारुभासम भजे चेन्द्रिकाकुन्द मन्दारहासं भजे सन्ततं रामभोपालदासं भजे लक्ष्मणप्राणरक्षाति रक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षम् भजे रामनामातिसम्प्राप्तरक्षम् क्षुद्भृताभिलनादं क्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्गम् केशं भुजाश्लेषितास्मं जय श्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमश्चक्रवाळं कटोरट्टहासं प्रभिन्नाब्जजाम् महासिंहनादत्रिशीर्ण त्रिलोकम् भजे चञ्जनेयम् प्रभुं वज्रकायम् रणेभीषणे मेघनादे सनादे सनाधे सरोषे समारोपिते मित्रमुखे खगानाम् घनानाम् सूराणां च मार्गे नटन्तं वहन्तं हनुमन्तमीडे कनद्रत्नजम्भारिदम्भोडिधारं कनद्दन्तनिर्धूतकालो ग्रदन्तम् पदाघातवीताब्धिभूतादिवासं प्रणक्षोणिदक्षं भजे पिङ्गळाक्षम् महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडाम् हरत्या सुते पादुपद्मानुरक्तो नमस्ते कपिश्रेष्ठरामप्रियो यः सुधा सिन्धुमुल्लङ्घ्यनाथोऽग्रदीप्तः सुधा चौषधिस्ता प्रगुप्तप्रभावः क्षणद्रोणशैलस्य सारेण सेतुं विना भूस्वयम् तः समर्धः

वनान्तर्घनं जीवनं दानवानां विपाट्य प्रहर्षात् हनुमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणाग्रूढगाढप्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनुमत्प्रभो मे दयालो महायोगिनो ब्रह्म रुद्रादयो वा न जायन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीदे प्रभो वा नरेन्द्रो नमस्ते नमस्ते महासद्भवाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यम् नमस्ते परिभृत्य सूर्याय तुभ्यं नमस्ते कार्याय तुभ्यम् नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम् हनुमद्भुजङ्गप्रयातम् प्रभाते प्रदोषेऽपि वाचा धरात्रेऽपि मात्यः पठन्नस्नतोऽपि प्रमुक्तागजालः सदा सर्वदा रामभक्तिं प्रयाति इति श्रीशङ्कराचार्यविरचिता श्रीमदाञ्जनेयभुजङ्गप्रयातस्तोत्रम् सम्पूर्णम् మన ఛానల్లో ప్రసారం అవుతున్న అన్ని భక్తి కార్యక్రమాలు మరియు ఇతర కార్యక్రమాల లింకు మీ మొబైల్కి రావాలి అనుకుంటే డిస్క్రిప్షన్ లో ఉన్న మా వాట్సాప్ గ్రూప్ లో జాయిన్ అవ్వండి అన్ని భక్తి కార్యక్రమాలు మిస్ కాకుండా వీక్షించండి ఆ భగవంతుని కృపకు కరుణకు పాత్రలు అవ్వండి మా కార్యక్రమాలను వాట్సాప్ గ్రూప్ లోను టెలిగ్రామ్ గ్రూప్ లోను మరియు ఫేస్బుక్ పేజీలోనూ కూడా వీక్షించవచ్చు